एवं नाटितरौद्रचेष्टितविभो। एवं नाटितरौद्रचेष्टितविभो। श्रीतापनीयाभिध। श्रीतापनीयाभिध। श्रुत्यन्तस्फुटगीतसर्वमहिमन्। श्रुत्यन्तस्फुटगीतसर्वमहिमन्। अत्यन्तशुद्धाकृते। अत्यन्तशुद्धाकृते। तत्तादृङ्निखिलोत्तरं पुनरहो। तत्तादृङ्निखिलोत्तरं पुनरहो। कस्त्वां परो लङ्घयेत्। कस्त्वां परो लङ्घयेत्। प्रह्लादप्रियहेमरुत्पुरपते। प्रह्लादप्रियहेमरुत्पुरपते। सर्वामयात् पाहि मां। சர்வாமயாத் பாஹி மாம். இந்த கடைசி லைன் மூணு வாட்டி சொல்லணும். Okay, three times you have to repeat. Prahlada Priya ஹேமருத்புரபதே சர்வாமயாத் பாஹி மாம். பிரஹ்லாத பிரிய ஹேமருத்புரபதே சர்வாமயாத் பாஹி மாம். பிரஹ்லாத பிரிய ஹேமருத்புரபதே சர்வாமயாத் பாஹி மாம். Now again let us repeat. एवं नाटितरौद्रचेष्टितविभो। एवं नाटितरौद्रचेष्टितविभो। श्रीतापनीयाभिध। श्रीतापनीयाभिध। श्रुत्यन्तस्फुटगीतसर्वमहिमन्। श्रुत्यन्तस्फुटगीतसर्वमहिमन्। अत्यन्तशुद्धाकृते। अत्यन्तशुद्धाकृते। तत्तादृङ्निखिलोत्तरं पुनरहो। तत्तादृङ्निखिलोत्तरं पुनरहो। कस्त्वां परो लङ्घयेत्। कस्त्वां परो लङ्घयेत्। प्रह्लादप्रियहेमरुत्पुरपते। प्रह्लादप्रियहेमरुत्पुरपते। सर्वामयात् पाहि मां। सर्वामयात् पाहि मां। प्रह्लादप्रियहेमरुत्पुरपते। सर्वामयात् पाहि मां। प्रह्लादप्रियहेमरुत्पुरपते। सर्वामयात् पाहि मां। प्रह्लादप्रियहेमरुत्पुरपते। सर्वामयात् पाहि मां. Now let us sing line by line slowly. एवं नाटितरौद्रचेष्टितविभो। श्रीतापनीयाभिध। एवं नाटितरौद्रचेष्टितविभो। श्रीतापनीयाभिध। श्रुत्यन्तस्फुटगीतसर्वमहिमन्। अत्यन्तशुद्धाकृते। श्रुत्यन्तस्फुटगीतसर्वमहिमन्। अत्यन्तशुद्धाकृते। तत्तादृङ्निखिलोत्तरं पुनरहो। कस्त्वां परो लङ्घयेत्। तत्तादृङ्निखिलोत्तरं पुनरहो। कस्त्वां परो लङ्घयेत्। பிரஹ்லாத பிரிய ஹேமருத்புரபதே சர்வாமயாத் பாஹி மாம். பிரஹ்லாத பிரிய ஹேமருத்புரபதே சர்வாமயாத் பாஹி மாம். பிரஹ்லாத பிரிய ஹேமருத்புரபதே சர்வாமயாத் பாஹி மாம். Now again let us sing line by line slowly. एवं नाटितरौद्रचेष्टितविभो श्रीतापनीयाभिध। एवं नाटितरौद्रचेष्टितविभो श्रीतापनीयाभिध श्रुत्यन्तस्फुटगीतसर्वमहिमन् अत्यन्तशुद्धाकृते। श्रुत्यन्तस्फुटगीतसर्वमहिमन् अत्यन्तशुद्धाकृते। तत्तादृङ्निखिलोत्तरं पुनरहो कस्त्वां परोलङ्घयेत्। तत्तादृङ्निखिलोत्तरं पुनरहो कस्त्वां परोलङ्घयेत्। प्रह्लादप्रियहेमरुत्पुरपते सर्वामयात् पाहि माम्। प्रह्लादप्रियहेमरुत्पुरपते सर्वामयात् पाहि माम्। प्रह्लादप्रियहेमरुत्पुरपते सर्वामयात् पाहि माम्. Now let us sing the full sloka slowly. एवं नाटितरौद्रचेष्टितविभो श्रीतापनीयाभिध श्रुत्यन्तस्फुटगीतसर्वमहिमन् अत्यन्तशुद्धाकृते। तत्तादृङ्निखिलोत्तरं पुनरहो कस्त्वां परो लङ्घयेत्। प्रह्लादप्रियहे मरुत्पुरपते सर्वामयात् पाहि माम्। प्रह्लादप्रियहे मरुत्पुरपते सर्वामयात् पाहि माम्। प्रह्लादप्रियहे मरुत्पुरपते सर्वामयात् पाहि माम्. Now again let us repeat the full sloka. एवं नाटितरौद्रचेष्टितविभो श्रीतापनीयाभिध श्रुत्यन्तस्फुटगीतसर्वमहिमन् अत्यन्तशुद्धाकृते। तत्तादृङ्निखिलोत्तरं पुनरहो कस्त्वां परो लङ्घयेत्। प्रह्लादप्रियहे मरुत्पुरपते सर्वामयात् पाहि माम्। प्रह्लादप्रियहे मरुत्पुरपते सर्वामयात् पाहि माम्। प्रह्लादप्रियहे मरुत्पुरपते सर्वामयात् पाहि माम्. Now let us practice how we should sing in the Parayanams. This version will be little bit faster, okay? एवं नाटितरौद्रचेष्टितविभो श्रीतापनीयाभिध श्रुत्यन्तस्फुटगीतसर्वमहिमन् अत्यन्तशुद्धाकृते। तत्तादृङ्निखिलोत्तरं पुनरहो कस्त्वां परो लङ्घयेत्। प्रह्लादप्रियहे मरुत्पुरपते। सर्वामयात् पाहि माम्। प्रह्लादप्रिय हेमहृत्पुरपते सर्वामयात् पाहि माम्। प्रह्लादप्रिय हेमहृत्पुरपते सर्वामयात् पाहि माम्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहम्। कृष्णा गुरुवायूरप्पा चरणं। सर्वत्र गोविन्दनाम सङ्कीर्तनं। गोविन्दा गोविन्दा।